सर्वेभ्यः नमः। संस्कृतभारत्याः इतिहासे अद्य कश्चन आनन्दस्य कालः आगतः अस्ति। दिनद्वयानन्तरं देहल्या दीनदयाल उपाध्यायमार्गे संस्कृतभारत्याः केन्द्रीयकार्यालयस्य प्रणव इत्याख्यस्य लोकार्पणं भविष्यति। अत्र समग्रेपि परिसरे अत्यन्तं हर्षोल्लासः अस्ति। अद्य केचन विधयः आरब्धाः, वेदमन्त्राः, शान्तिपाठाः, सर्वविधं विधिजातम् अद्य आरब्धमस्ति। देशस्य नानाकोणेभ्यः धनदातारः, संस्कृतभारत्याः ज्येष्ठकार्यकर्तारः, संस्कृतप्रेमिणः, अन्येपि सामाजिकः उन्नताधिकारिणः अत्र उपस्थिताः भविष्यन्ति। संस्कृतभारत्याः कार्यं यद् 1981 वर्षे आरब्धं, तस्य कार्यस्य एतस्मिन् प्रवासे एषः एकः उत्तमः घट्टः। अहं संस्कृतभारती प्रतिनिधिरूपेण भवतः सर्वानपि एतस्मिन् कार्यक्रमे निमन्त्रये। एषः कार्यालयः अग्रे केन्द्रीयः केवलं न अन्ताराष्ट्रीयकार्यालयो अपि भविष्यति। अत्र विभिन्नाः गतिविधयः भविष्यन्ति, विभिन्नाः प्रकल्पाः प्रचलिष्यन्ति। संस्कृतमातुः सेवायां यद्यद्वा अपेक्षितं कार्यमस्ति तदेतत् एतं कार्यालयं लक्ष्यीकृत्य भविष्यति। अतः अत्यन्तं सन्तोषः अस्ति। भवतां सर्वेषां पुनरेकवारं स्वागतं। वदतु संस्कृतं, जयतु भारतम्।